हरि ओम नमो भगवते वासुदेवाय। द्वितीय स्कंदः दशमोऽध्यायः। श्रीशुक उवाच। अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मनवन्तरे सानुकथा निरोधो मुक्तिराश्रयः। दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा। भूतमात्तेन्द्रियधियां जन्मसर्ग उदाहृतः ब्रह्मणो गुणवैषम्याद् विसर्गः पौरुषः स्मृतः। स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रह मनवन्तराणि सद्धर्म ऊतयः कर्मवासनः। अवतारानुचरितं हरिश्चास्यानुवर्तिनां सताम् ईशकथः प्रोक्ता नानाख्यानोपबृंहितः। निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः। आभासश्च निरोधश्च यतश्चाध्यवसीयते स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते। योऽध्यात्मिकोऽयं पुरुषः सोऽवावेवाधिदैविकः यस्तत्रो भयविच्छेदः पुरुषो यादिभौतिकः। एकमेकतराभावे यदा नोपलभामहे त्रितयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः। पुरुषोऽण्डं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनो यनमन्विच्छन् अपोस्त्राच्छिच्छुचि शुचिः। तास्वात्सि स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदापः पुरुषोद्भवः। द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया। एको नानात्वमन्विच्छन् योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवो मायया व्यसृजत् त्रिधा। अधेदैवमथाध्यात्मम् अधिभूतम् इति प्रभुः यथैकं पौरुषं वीर्यं त्रिधा विद्यत तच्छृणु। अन्तः शरीर आकाशात् पुरुषस्य विचेष्टतः ओजः सहोबलं जज्ञे ततः प्राणो महानसुः। अनुप्राणन्ति यं प्राणः प्राणन्तं सर्वजन्तुषु अपानन्तमपानन्ति नरदेवमिमानुगः। प्राणेन क्षिपता क्षुत्रद् अन्तरा जायते प्रभुः पिपासतो यच्छतश्च प्राङ्मुखं निरभिद्यत। मुखतस्तालुविनिर्भिन्नं जिह्व्या तत्रोपजायते ततो नानारसो यज्ञे जिह्वया योऽधिगम्यते। विवक्षतो विवक्षुर्मुखतो भूम्नो वह्निर्वाग्व्याहृतं तयोः जले चैतस्य सुचिरं निरोधः समजायत। नासिके निरभिद्येतां दोधूयते नभस्वती तत्र वायुर्गन्धवहो घ्राणो न सेजगच्छतः। यदात्मनि निरालोकम् आत्मानं च दिद्रच्छतः निर्भिन्ने यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः। बोध्यमानस्य ऋषिभिरात्मनस्तज्जिघ्रच्छतः करणौ च निरभिद्येतां दिशः श्रोत्रं गुणग्रह। वस्तुनो मृदुकाठिन्य
लघु गुरुवोष्णशीततां जिग्रच्छतस्त्वं निर्भिन्ना तस्यां रोममहीरुहः तत्र चान्तर्बहिर्वातस्त्वचा लब्धगुणो व्रतः हस्तौ रुरुहतुस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रश्च आदानमुभयाश्रयम् गतिं जिगीषतः पादौ रुरुहातेऽभिकामिकां पद्भ्यां यज्ञः स्वयं हव्यं कर्मभिः क्रियते नृभिः निरविद्यत शिष्णो वै प्रजानन्दामृतार्थिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सिस्रच्छोर्धातुमलं निरविद्यत वैगुदं ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आसिस्रप्सो पुरः पुर्या नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वम् उभयाश्रयम् आदित्सोरन्नपानानाम् आसन् कुच्छन्त्रिनाडयः नद्यः समुद्राश्च तयोस्तुष्टिः पुष्टिस्तदाश्रये निदिध्यासोरात्ममायां हृदयं निरविद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पकाम एव च त्वक्चर्ममांसरुधिरं मेदो मज्जास्ति धातवः भूम्यप्तेजो मया सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलं ते व्याहृतं मया मय्यादिभिश्चावरणैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः सवाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रिया धत्ते सकर्मा कर्मकः परः प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याध्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् मात्ररक्षः पिशाचांश्च प्रेतभूतविनायकान् कूष्माण्डोन्मादवेतालान् यातुधानान् ग्रहानपि खगान् मृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् द्विविधाश्चतुर्विधा येन्ये जलस्थलनभौकशः कुशला मिश्रः कर्मणां गतयस्त्विमः सत्त्वं रजस्तम इति त्रिस्रसुरनरनारकः तत्राप्येकैकशो राजन् विद्यन्ते गतयस्त्रिधा यदैकैकतरोऽन्याभ्यां स्वभाव उपहन्यते स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं तिर्यं नरसुरादिभिः ततः कालाग्निरुद्रात्मा यत्सृष्टम् इदमात्मनः सन्नियच्छति कालेन घनानीकमिवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः नित्थं भावेन हि परं द्रष्टुर्मर्हन्ति सूरयः
नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत्। अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृतवैकृतः परिमाणं च कालस्य कल्पलक्षणविग्रहं यथा पुरस्ताद्व्याख्यास्ये पाद्मं कल्पमथो शृणु। शौनक उवाच यदाहनो भवान् सूत छत्ता भागवतोत्तमः चचार तीर्थानि भुवस्त्यक्त्वा बन्धून् सुदुस्त्यजान्। कुत्र कौसारवेस्तस्य संवादोऽध्यात्मसंसृतः यद्वास भगवास्तस्मै पृष्टस्तत्त्वमुवाचः। ब्रूहि नस्तदिदं सौम्य विदुरस्य विचेष्टितं बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः। सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन्महामुनिः तद्वोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः। इति जय जय श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानवर्णनं नाम दशमोत्सवः। श्रीकृष्णार्पणमस्तु। ओं नमो भगवते वासुदेवाय। इति द्वितीयस्कन्धः समाप्तः। हरि ओं तत्सत्। हरि ओं तत्सत्। हरि ओं तत्सत्।